<laughs> <laughs> ം എല്ലാ ദുഃഖങ്ങളും ദുരിതങ്ങളും നീങ്ങി സന്തോഷകരമായ ജീവിതത്തിനായി നിത്യാനന്ദമയനായ ശ്രീകൃഷ്ണ ഭഗവാന്റെ ഈ മന്ത്രം ദിവസവും പതിനെട്ട് തവണ വീതം ജപിക്കുക ജീവിതത്തിൽ മാറ്റങ്ങളുണ്ടായി സന്തോഷം നിറയുന്നത് നമുക്ക് അനുഭവിച്ചറിയാൻ കഴിയും बिभ्रद्बर्हैर्विरचितशिखश्चित्रभूषाभिरामा कृत्वा वेणो सुषिरमधरे पक्वबिम्बप्रकाशे गायन् गोपीयुवती सहितो नन्दये नन्दसूनो അർത്ഥം മേഘം പോലെയുള്ള കൂടിയവനും താമര ഇതൾ പോലുള്ള നേത്രങ്ങളോടുകൂടിയവനും ശംഖ ചക്രം എന്നിവ കൈകളിലും ധരിച്ചിരിക്കുന്നവനും സുന്ദരമായ മുടിക്കെട്ടിൽ മയിൽപീലികൾ ചൂടിയവനും തിളങ്ങുന്ന ആഭരണങ്ങളെ കൊണ്ട് ശോഭിക്കുന്ന മനോഹരമായ ശരീരത്തോടു കൂടിയവനും ചുവന്ന് തൊണ്ടിപ്പഴം പോലുള്ള അധരത്തിൽ ഓടക്കുഴൽ ചേർത്ത് ഗാനങ്ങൾ പുറപ്പെടുവിക്കുന്നവനും ആനന്ദമയനായി ഗോപ ഗോപസ്ത്രീകളോടുകൂടി നിൽക്കുന്നവനുമായ ശ്രീകൃഷ്ണ ഭഗവാൻ നമ്മെ ആനന്ദിപ്പിക്കട്ടെ कृत्वा वेणो सुषिरमधरे पक्वबिम्बप्रकाशे गायन् गोपी युवती सहितो नन्दये नन्दसूनो मेघश्यामं कमलनयनश्चत्रशङ्खौ भूषाभिराम कृत्वा वेणो सुषिरमधरे पक्वबिम्बप्रकाशे गायन् गोपी युवती सहितो नन्दये नन्दसूनो श्यामं कमलनयनश्चत्र शङ्खौ भुजाभ्य बिभ्रद्बर्हैर्विरचितशिखश्चित्र भूषाभिराम कृत्वा वेणो सुशिरमधरे पक्वबिम्बप्रकाशे गायन गोपी युवती सहितो नन्दये नन्दसूनो मेघश्यामं कमलनयनश्चत्रशङ्खौ भुजाभ्या बिभ्रद्बर्हैर्विरचितशिखश्चित्रभूषाभिराम वेणो सुषिरमधरे पक्वबिम्बप्रकाशे गायन् गोपीयुवती सहितो नन्दये नन्दसूदो मेघश्यामं कमलनयनश्चत्र शङ्खौ भुजाभ्य बर्हैर्विरचितशिखश्चित्र भूषाभिराम कृत्वा वेणो सुषिरमधरे पक्वबिम्बप्रकाशे गायन् गोपीयुवती सहितो नन्दये नन्दसूनो कमलनयनश्चित्र कमलनयनश्चत्रशङ्खौ भुजाभ्याम् बिभ्रद्बर्हैर्विरचितशिखश्चित्र भूषाभिराम कृत्वा वेणो सुषिरमधरे पक्वबिम्बप्रकाशे गायन् गोपी युवती सहितो नन्दये नन्दसूर्नो मेघश्यामं कमलनयनश्चत्रशङ्खौ भुजाभ्य बिभ्रद्बर्हैर्विरचितशिखश्चित्र शिरमधरे पक्वबिम्बप्रकाशे गायन् गोपीयुवती सहितो नन्दये नन्दसूनो मेघश्यामं कमलनयनश्चत्र विरचितशिखश्चिभूषाभिराम कृत्वा वेणो सुषिरमधरे पक्वबिम्बप्रकाशे गायन् गोपीयुवती सहितो नन्दये नन्दसूनो कमलनयनश्चत्र कमलनयनश्चत्रशङ्खौ भुजाभ्य बिभ्रद्बर्हैर्विरचितशिखश्चित्र भूषाभिराम कृत्वा वेणो सुशिरमधरे पक्वबिम्बप्रकाशे गाय गोपी युवती सहितो नन्दये नन्दसूनो मेखश्यामं कमलनयनश्चत्र शङ्खौ भुजाभ्या बिभ्रद्बर्हैर्विरचितशिखश्चित्रभूषाभिराम वेणो सुषिरमधरे पक्वबिम्बप्रकाशे गायन् कोपीयुवती सहितो नन्दये नन्दसूदो मेघश्यामं कमलनयनश्चत्र बर्हैर्विरचितशिखश्चित्रभूषाभिरामा कृत्वा वेणो सुषिरमधरे पक्वबिम्बप्रकाशे गायन् गोपीयुवती सहितो नन्दये नन्दसूर्णो मे श्यामम् कमलनयनश्चत्रशङ्खौ भुजाभ्याम् भुजाभ्य बिभ्रद्बर्हैर्विरचितशिखश्चित्र भूषाभिराम कृत्वा वेणो सुषिरमधरे पक्वबिम्बप्रकाशे गायन् गोपीयुवती सहितो नन्दये नन्दसूनो मेघश्यामं कमलनयनश्चत्रशङ्खौ शङ्खौ भुजाभ्य बिभ्रद्बर्हैर्विरचितशिखश्चित्र कृत्वा वेणो सुशिरमधरे पक्वबिम्बप्रकाशे गायन् गोपी युवती सहितो नन्दये नन्दसूनो मेघश्यामं कमलनयनश्चत्रशङ्खौ शङ्खौ भुजा भूषाभिराम कृत्वा वेणो सुषिरमधरे पक्वबिम्बप्रकाशे गायन् गोपीयुवती सहितो नन्दये नन्दसूनो श्यामं कमलनयनश्चत्र शङ्खौ भुजाभ्य बिभ्रद्बर्हैर्विरचितशिखश्चित्र भूषाभिरामा कृत्वा वेणो सुषिरमधरे पक्वबिम्बप्रकाशे गायन् कोपी युवती सहितो नन्दये नन्दसूनो मेखश्यामं कमलनयनश्चत्रशङ्खौ शङ्खौ भुजाभ्य बिभ्रद्बर्हैर्विरचितशिखश्चित्रभूषाभिराम वेणो सुषिरमधरे पक्वबिम्बप्रकाशे गायन् गोपीयुवती सहितो नन्दये नन्दसू मेघश्यामं कमलनयनश्चत्रशङ्खौ शङ्खौ भुजाभ्या बर्हैर्विरचितशिखश्चित्रभूषाभिरामा कृत्वा वेणो सुषिरमधरे पक्वबिम्बप्रकाशे गायन् गोपी युवती सहितो नन्दये नन्दसूनो श्यामं कमलनयनश्चत्रशङ्खौ शङ्खौ भुजाभ्या बिभ्रद्बर्हैर्विरचितशिखश्चित्रभूषाभिराम कृत्वा वेणो सुषिरमधरे पक्वबिम्बप्रकाशे गायन् गोपी युवती सहितो नन्दये नन्दसून्